హలో అండి గుడ్ మార్నింగ్ టు ఆల్ ఈరోజు మా పిల్లలందరూ చదివిన సరస్వతి అష్టోత్తరం విందామా అలాగే కొన్ని శ్లోకాలు కూడా విందాం ఓం సరస్వతే నమ ఓం ఓం బడ్డాయ ఓం నమే నమ ओम श्रीपा दये नमः ओम पद्मनिलयायै नमः ओम पद्माक्षय नमः ओम ओम पद्मवक्रायै नमः ओम शिवानुजायै नमः ओम पुस्तकद्रते नमः ओम या... O Nasinley na maha, O maha Sriaya na maha, O Malinley na O maha Bhoga na O maha na ॐ गायै नमः ॐ सुरवन्दितायै नमः ॐ महाकाल्यै नमः महापाशाय नमः ॐ नमाकाराय नमः ॐ कुशाय नमः ओम सीताए नमः ओम वेमलाए नमः ओम विष्णायै नमः ओम विद्यानमाले नमः ओम वष्णायै नमः ओम छंडकायै नमः ओम छंडवदनायै नमः य ॐ वाक्क्येव्यै नमः ॐ वसुधाय नमः ॐ तीव्रायै नमः ॐ महा ये नमः ॐ भारत्ये नमः ॐ भामाय नमः ॐ गोविन्दाय नमः ॐ नमः धन्यवादः ॐ शिवाय नमः ॐ जटिलाय नमः ॐ विद्यावासाय नमः ओम बिंदियाचला विराजिताये नमः ओम छंडिकाये नमः ओम वैष्णव्यै नमः ओम ब्रह्मायै नमः ओम ब्रह्मज्ञानैकसाधनायै नमः ओम सौदामण्यै ॐ सुभद्राय नमः ॐ सुरपूजिताय नमः ॐ सुवासिन्यै नमः ॐ सुनासाय नमः ॐ विनिद्राय नमः ॐ पद्मलोचनाय नमः ॐ विद्यपाय नमः ॐ विशालाक्षय नमः ब्रह्मज्यायाय नमः त्रिकालज्ञानै नमः ओम त्रिगुणाये नमः ओम शास्त्ररूपिण्यै नमः ओम सुम्बासुर प्रमद प्रमधिण्यै नमः ओम सबदायै नमः ओम सर्वात्मिकाये नमः ओम रक्तबीज निहन्त्रयै नमः ओम छामुंदायै नमः ओम अम्बिकायै नमः ॐ मुण्डकाय प्रहरणाय नमः ॐ धूम्रलोचनमर्दिन्यै नमः ॐ सर्वदेवस्तुतायै नमः ॐ सौम्यायै नमः ॐ सुरासुरनमस्कृतायै नमः ॐ कालरात्रै नमः ओ कलाधारा नम ओं सौभाग्य ओं वागद्याय नम वरारोहाय नम ओं सरस्वत नम नमः नम बारिचासना नम चित्राम्बरायै नमः ॐ चित्रगन्धायै नमः ॐ चित्रमार्याविभूषिताय नमः ॐ कान्तायै नमः ॐ कामप्रदायै नमः संध्याये नमः ओम विद्यादर सुपूजिता ये नमः ओम श्वेताननाय ये नमः नीलभुजाये नमः ओम चतुर्वर्ग फलप्रदाये नमः चतुरासन ओम चुरासनसाम्राजा नमः ओम मध्याय नमः ओम निरंजनाय ओम हंससनाय नमः ओम नीलजंगा नमः ओम ब्रह्म नमः इति श्री सरस्वती अष्टोत्रम समाप्तम् ද වලේ කාම පෙනි සිද්්‍යියා සම්බම් පවශමී සිත්්‍රය බවතු තර තෑවඩ සඩ පූජ වද්‍යන වද්ජන බූසය සවර සවවර ස්මාක්කන් තන්නෙදී සන්නෙදම් කියිය සවදඩුශමාකා Bela Brahma Swa Bhupani Vasuva Peetha Sitaya Saraswati Namu Siddhe Ganga Bhavani Gayatri Kali Rakshmi Saraswati Vajra -raja Vajraswari Bhava Himalaya Sivarita ॐ श्री सरस्वत्ये नमः विहितनमस्कार शरण्यां सुखप्रदाम् ओङ्कारपूरिता नामार्चनां शुभप्रदां पुरस्कारै सहिता दर्शनां फलप्रदां वासरक्षेत्रदेवीं भज सरस्वती मातरम् भिषेखेन कामिताफलदायिका का, नैवेद्य निवेदनेन सकलादशाधिकां नीराजनदर्शनेन सकलादशाधिकां पासदक्षेत्रदेवीं भज सरस्वती मातरम् नमोस्तु महामण्डलधीक्षा भिक्षमहादात्रे नमोस्तु महामन्त्रतन्त्रप्रवीणाय नमोस्तु सहस्रारचक्रनिलयाय नमोस्तु बासरक्षेत्रे विलसितायै नमोस्तु बासरक्षेत्रे विलसितायै सरस्वती नमस्तुभ्यम् वरदे कामरूपिणि विद्यारम्भम् करिष्यामि सिद्धित् भवतु मे सदा पद्मपत्रविशालाक्षि पद्मकेसरवन्दिनी नित्यपद्मालयाम् देवी सामान् पातु सरस्वती सारदिन्दुविकास मन्दहासाम् स्फुरदिन्दि वरलोचनाभिरामम् अरविन्द समान सुन्दरस्य अरविन्दसना सुन्दरीमुपासे शरणं कर्वाणि शरणदं ते शरणं वाणि सरासरोपजीन्यम् करुणामातृनैः कटाक्षपत्यै कुरु मामम् वस्तुथार्दवाहा शारदा शारदाम्बोज वदना वदनाम्बुजे वदना సర్వదా సర్వదాస్మాకం సన్నిధి సన్నిదిం క్రియత్ ఇతి శ్రీ సరస్వతి స్తుతిహి ఈవినింగ్ సెక్షన్ లో మళ్ళీ కలుసుకుందాం నమస్కారం